रिकॉर्ड करो। ओम गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। ओम नमः पाणिनिकात्यायन पतंजलिभ्यः शब्द विद्या संप्रदाय कर्तृभ्यो नमो वंश ऋषिभ्यो नमो महद्भ्यो नमो गुरुभ्यः। व्याकरण शास्त्रे महाभाष्यं पठामः, पस्पशान्धिकं पठामः। तत्र ह्यः अधीतानां पंक्तीनाम् अद्य पुनरेकवारं वाचनानुवाचनं कृत्वा अग्रे गच्छामः। किं पुनरिदं व्याकरणमेव अधिजिगांसमानेभ्यः। किं पुनरिदं व्याकरणमेव अधिजिगांसमानेभ्यः प्रयोजनमन्वाख्यायते प्रयोजनमन्वाख्यायते न पुनरन्यदपि किञ्चित् न पुनरन्यदपि किञ्चित् ओमित्युक्त्वा वृत्तान्तशः ओमित्युक्त्वा वृत्तान्तशः शम् इत्येवमादीन् शब्दान् पठन्ति शम् इत्येवमादीन् शब्दान् पठन्ति पुरा कल्प एतदासीत् पुरा कल्प एतदासीत् संस्कारोत्तरकालं ब्राह्मणा व्याकरणं स्माधीयते संस्कारोत्तरकालं ब्राह्मणा व्याकरणं स्माधीयते तेभ्यः तत्तत् स्थान करण नादानुप्रदानज्ञेभ्यः तेभ्यः तत्तत् स्थान करण नादानुप्रदानज्ञेभ्यः वैदिकाः शब्दा उपदिश्यन्ते वैदिकाः शब्दा उपदिश्यन्ते अद्यत्वेन तथा अद्यत्वेन तथा वेदमधीत्य त्वरिता वक्तारो भवन्ति वेदमधीत्य त्वरिता वक्तारो भवन्ति वेदान्नो वैदिकाः शब्दाः सिद्धा लोकाच्च लौकिकाः वेदान्नो वैदिकाः शब्दाः सिद्धाः लोकाच्च लौकिकाः अनर्थकं व्याकरणम् इति अनर्थकं व्याकरणम् इति तेभ्यः एवं विप्रतिपन्न बुद्धिभ्यः अध्येतृभ्यः तेभ्यः एवं विप्रतिपन्न बुद्धिभ्यः अध्येतृभ्यः आचार्यः इदं शास्त्रमन्वाचष्टे आचार्यः इदं शास्त्रमन्वाचष्टे इमानि प्रयोजनानि अध्येयं व्याकरणमिति इमानि प्रयोजनानि अध्येयं व्याकरणमिति उक्तः शब्दः स्वरूपमप्युक्तं प्रयोजनान्यप्युक्तानि उक्तः शब्दः स्वरूपमप्युक्तं प्रयोजनान्यप्युक्तानि अथ शास्त्रनिर्माणरीतिनिरूपणाधिकरणम् अथ शास्त्रनिर्माणरीतिनिरूपणाधिकरणम् शब्दानुशासनमिदानीं कर्तव्यम् शब्दानुशासनमिदानीं कर्तव्यम् किं शब्दोपदेशः कर्तव्यः आहोस्विदपशब्दोपदेशः आहोस्विदुभयोपदेशः इति किं शब्दोपदेशः कर्तव्यः आहोस्विद् अपशब्दोपदेशः आहोस्विद् उभयोपदेशः इति अन्यतर उपदेशेन कृतं स्यात् अन्यतर उपदेशेन कृतं स्यात् तद् यथा तद्यथा एतावत् कालम् एतावत् पर्यन्तं वयं पठितवन्तः। तत्र किमर्थं भवान् अथ शब्दानुशासनम् इत्युक्त्वा व्याकरणशास्त्रस्य प्राधान्यं बोधयति अंगभूतस्य
अंगिनः वेदस्य खलु भवता प्राशस्त्यं वक्तव्यम् इति पूर्वपक्षः। तदा आचार्यः वदति पुराकल्पे एतदासीत्। पूर्वकाले किं कुर्वन्ति? संस्कारोत्तरकालम्, उपनयन संस्कारोत्तरकालं ब्राह्मणाः व्याकरणं स्माधीयते, व्याकरणाध्ययनं कुर्वन्ति स्म। न अद्यत्वे तथा। इदानीं सर्वम् एवं न कुर्वन्ति। त्वरिताः वक्तारो भवन्ति। वेदमधीत्य शीघ्रं वेदाध्ययनं कृत्वा धनसम्पादन, विवाहादिकं कृत्वा धनसम्पादने एव मतिं कुर्वन्ति इति। पूर्वकालेपि सर्वेषु कालेषु समानकार्याणि एव। अतः आचार्यः वदति अनर्थकं व्याकरणं। तद्मात्रं न, किं वदन्ति इत्युक्ते वेदान्नो वैदिकाः शब्दाः सिद्धालोकाच्च लौकिकाः, किमर्थं व्याकरणमध्येयम् इत्यपि पृच्छन्ति। व्याकरणशास्त्रेण प्रयोजनं किम् इति पृच्छन्ति। एवं विप्रतिपन्नबुद्धिभ्यः अध्येतृभ्यः, येषां बुद्धिः विपरीता जाता, तादृशेभ्यः अध्येतृभ्यः इदं शास्त्रम् आचार्यः करुणया अन्वादिष्टे इति उक्त्वा अग्रिमचर्चां वदति। इदानीं शब्दानुशासनम् इदानीं कर्तव्यम्। किं शब्दोपदेशः कर्तव्यः, आहोस्विद् अपशब्दोपदेशः, आहोस्विद् उभयोपदेशः। उभयोः अपि शब्दापशब्दयोः उपदेशः कर्तव्यः वा? शब्दस्य मात्रं, शब्दः नाम स्मरणीयं सर्वदा साधुशब्दः, साधुशब्दस्य उपदेशः कर्तव्यो वा अथवा अपशब्दानाम् उपदेशः कर्तव्यः वा? कस्य उपदेशः कर्तव्यः इत्युक्ते शब्दानुशासनम् इत्युक्तं शब्दः इति पदेन यदि साधुशब्दाः तर्हि साधुशब्दानाम् अनुशासनम्। शब्दः इति शब्दम् अपशब्दवाचकं स्वीकुर्मः तर्हि अपशब्दोपदेशः स्वीकर्तव्यः। शब्दः उभयोरपि वाचकः इति यदि स्वीकुर्मः तर्हि उभयोपदेशः कर्तव्यः। किं वा कर्तव्यम्? तदा वदति अन्यतर उपदेशेन कृतं स्यात्। अत्र वदति अन्यतरस्य उपदेशः, किमपि एकं करोतु तद् पर्याप्तम्, एकं कार्यं करणीयम्, उभयस्यापि आवश्यकता नास्ति। उभयोपदेशः इति पक्षः मास्तु। यदि शब्दोपदेशं कुर्मः तर्हि अपशब्दोपदेशः कृतः एव स्यात्, पर्याप्तः इति अर्थः। अथवा यदि अपशब्दोपदेशं कुर्मः तर्हि साधुशब्दोपदेशः कृतः एव स्यात् इति कश्चन वदति। अन्यतर उपदेशेन कृतं स्यात्, तस्य दृष्टान्तमपि दर्शयति। तद्यथा भक्ष्यनियमेन अभक्ष्यप्रतिषेधो गम्यते। एते पदार्थाः भक्ष्याः इति यदि वदामः तर्हि एते अभक्ष्याः इति गम्यते। एवमस्ति खलु? एते भक्ष्याः इति भक्ष्यविधिः तावत् एकः वदति भक्ष्यविधिः तावत् न कर्तव्यः। किमर्थं? यस्य बुभुक्षा अस्ति सः स्वयमेव किमपि भक्षयेत्। अतः भक्षणं शास्त्रेण विधातव्यम् इति कार्यं नास्ति। शास्त्रविधिः अस्ति इति ज्ञात्वा वा जनाः खादन्ति? एवं नास्ति खलु। बुभुक्षा अस्ति, जनाः भोजनं कुर्वन्ति। तथा नास्ति भो। किं वदति? अभक्ष्यं तावत् न विधेयम्। तथापि शास्त्रं किं करोति? एतदेतद् भक्ष्यम् इति वदति। नियमः एवं नियमसूत्रविषये वदति सिद्धे सति आरम्भः नियमाय भवति। इदानीं यत् कार्यं लोके आल्रेडी सिद्धमस्ति पुनः तद्विषये यदा विधानं करोति तद् नियमनं करोति इति व्याकरणशास्त्रस्य नियमः। तेन किं ज्ञायते? एतद् अहं यान् पदार्थान् न खादतु इति वदामि, तद् अतिरिक्तान् अन्यान् सर्वान् भवान् खादितुं शक्नोति। सः सर्वमपि भक्षयितुं प्रवृत्तः। शास्त्रेण विहितं वा शास्त्रेण प्रतिषिद्धं वा इति ज्ञानमेव नास्ति तस्य। पुरतः यद्यदागतं तत्सर्वमपि खादितुं सः प्रवृत्तः। बुभुक्षया पीडितः सन् कश्चन सामान्यः जनः, परन्तु वेदवाक्यं श्रुत्वा शास्त्रवाक्यं श्रुत्वा सः अभक्ष्य भक्षणात् निवर्तते। तद्यथा
भक्ष्यनियमेन अभक्ष्य प्रतिषेधो गम्यते पंच पंचनखा भक्ष्याः इत्युक्ते गम्यते एतद् अतः अन्ये अभक्ष्याः एवञ्च पंचनखानां मध्ये पंच एव भक्ष्याः इत्युक्ते इतर पंचनखाः न भक्षणीयाः इति ज्ञायते एवञ्च अत्र विधिमुखेन निषेधः क्रियते अन्यत्र निषेधमुखेन विधिः अभक्ष्य प्रतिषेधेन च भक्ष्यनियमः तद्यथा तदानीं भक्ष्यनियमः करणीयः अभक्ष्यः ग्राम्यकुक्कुटः अभक्ष्यः ग्राम्यसूकरः इत्युक्ते गम्यते एतत् आरण्यः भक्ष्यः आरण्यः कुक्कुटः आरण्यः सूकरः भक्षयितुं योग्यः इति ज्ञायते शशकः शल्लकी गोधा खड्गी कूर्मश्च पंचमः इति पंचनखाः मृगाः एव खादनीयाः पंचनखयुक्ताः पंचमृगाः खाद्यन्ताम् अन्यान् मृगान् मा खादतु इति वदति तर्हि किं करोति प्रथमं भक्ष्यनियमेन अभक्ष्य प्रतिषेधं करोति तदनन्तरम् अभक्ष्य प्रतिषेधेन भक्ष्यनियमः अभक्ष्य प्रतिषेधेन भक्ष्यनियमः अभक्ष्य प्रतिषेधः कः अभक्ष्यः ग्राम्यकुक्कुटः अभक्ष्यः ग्राम्यसूकरः यदा बुभुक्षा बाधा भवति तदानीं स्वपुरतः यद्यद् विद्यते तत् सर्वमपि खादितुं प्रवृत्तः पुरतः ग्राम्यकुक्कुटः अपि अस्ति आरण्यकुक्कुटः अपि अस्ति पुरतः ग्राम्यसूकरः अपि अस्ति सूकरः नाम वराहः ग्राम्यसूकरः अपि अस्ति ग्राम्य आरण्यसूकरः अपि अस्ति ग्रामे भवः ग्राम्यः अरण्ये भवः आरण्यः बुभुक्षा बाधया अविशेषेण एतत् भक्षणीयम् एतत् न भक्षणीयम् इति विभागं विना सर्वमपि खादितुं प्रवृत्तः तदानीम् एकं वाक्यं प्रतिषेधात्मकं वाक्यं नियमरूपं वाक्यं नास्ति तत् प्रतिषेधं करोति तद् वाक्यं नियमनं नास्ति तद् प्रतिषेधमेव करोति पंचनखाः अनेके मृगाः सन्ति यदा बुभुक्षाबाधा जाता तदानीं पुरतः ये पंचनखाः मृगाः सन्ति खाद्यत्वेन ते सर्वेपि पुरतः आगताः तदानीं पंचनखाः भक्ष्याः एते भक्ष्याः इत्युक्ते एते एव भक्ष्याः तर्हि बहूनां पंचनखानां मृगाणां मध्ये एते एव पंचनखाः भक्षणीयाः इति नियमः पंचनखानां मध्ये ये पंचमृगाः निर्दिष्टाः तान् विहाय इतरे सर्वेपि त्यक्तव्याः इतरेषु तस्य प्रवृत्तिः न भवति वेदवाक्य विधानं किमर्थं नियमः इत्युक्ते तत्र इति पृष्टे पूर्वमेव सिद्धं 20 पंचनखाः मृगाः सन्ति सर्वान् अपि मृगान् खादितुं प्रवृत्तः यदि सर्वान् खादितुं प्रवृत्तः तर्हि शास्त्रेण ये पंचमृगाः निर्दिश्यन्ते तानपि भक्षयितुम् अयं प्रवृत्तः शास्त्रं किमर्थं पंचभक्षणीयाः वदति इति पृष्टे सिद्धे सत्यारम्भः इति अहम् उक्तवान् एवं पंचनखानां मध्ये एतान् पंचमृगान् खादितुं प्रवृत्तः तदा एतदेव खादनीयम् इति एतद् वाक्यं बोधयति अन्येषां विषये प्रतिषेधः स्वतः एव सिद्ध्यति प्रतिषेधमुखतः प्रतिषेधः वस्तुतः साक्षात् मुखतः न प्रतिपादितः अपितु नियमवाक्येन प्रतिपादितः अन्यत्र तु प्रतिषेधः साक्षात् क्रियते इदानीम् अभक्ष्यः ग्राम्यकुक्कुटः अभक्ष्यः ग्राम्यसूकरः इत्युक्ते गम्यते एतत् आरण्यः भक्ष्यः एवं एतेन दृष्टान्तद्वयेन किं ज्ञायते एकस्मिन् कार्ये प्रतिषेधः विधिः इत्येतद् उभयमपि न आवश्यकम् यदि प्रतिषेधः क्रियते तर्हि नियमः स्वतः ज्ञातुं शक्यः यदि नियमः क्रियते तर्हि प्रतिषेधः स्वयमेव ज्ञातुं शक्यते अतः अत्रापि एते शब्दाः अत्र किं वदति
एते एते शब्दाः साधु शब्दाः इत्युक्ते अतोऽन्ये अपशब्दाः इति स्वतः जानाति शिष्यः। एते एते अपशब्दाः इति वदतु तर्हि जानाति एते एते साधु शब्दाः इति। अतः किमपि एकं करोतु, द्वयोर् मध्ये एकं किमपि करोतु, अन्यतरोपदेशः एव भवतु। एवमिहापि यदि तावत् शब्दोपदेशः क्रियते गौरित्येतस्मिन् उपदिष्टे गम्यते एतत् गाव्यादयः अपशब्दाः। गौः इति कथं शब्दोपदेशं करोति? गौः गौः अयं साधु शब्दः। इतः परं साधून् शब्दान् अहं वदामि। गौः, अश्वः, पुरुषः, हस्ती, शकुनिः, मृगः, ब्राह्मणः, एवं साधु शब्दाः पूर्वम् आचार्येण पतञ्जलिना सूचिता। गौः इत्येतस्मिन् उपदिष्टे कीदृशं ज्ञानं भवति? पश्यतु, सः शब्दद्वयं जानाति, लोकव्यवहारं दृष्टवान्। लोके कश्चन जनः गौः इति वदति, अन्यः गावी, गोणी, गोता, गोपोतलिका, कौ, गाय, एवं सर्वासु भाषासु सर्वं वदति। एवञ्च एकस्यैव चतुष्पात् जन्तोः एते सर्वे वाचकाः इति तस्य बुद्धौ अस्ति। यतः यं कमपि शब्दम् आदाय व्यवहर्तुम् अहं शक्नोमि इति सः जानाति। तर्हि गुरुः उपदिशति, पश्यतु, सत्यं शब्दापि सन्ति भवतः पुरतः, अपशब्दापि सन्ति, एते साधु शब्दाः अतोऽन्ये अपशब्दाः इति सः स्वयं जानाति। गुरुः किं वदति? एते एते साधु शब्दाः इति मात्रं वदति। ततः गम्यते अतोऽन्ये अपशब्दाः। एतत् सर्वं सूक्ष्म बोधनरीतिः, कथं बोधनीयम् इति। गौः इत्येतस्मिन् उपदिष्टे गम्यते, गम्यते इत्युक्ते ज्ञायते। गत्यर्थानां ज्ञानार्थकत्वम् इति वदन्ति। सर्वदा यत्र कुत्रापि गतिः अस्ति चेत् ज्ञानम् इत्यर्थः। ज्ञायते एतद् गाव्यादयः अपशब्दाः, गावी, गोणी इत्यादयः अपशब्दाः। अथ अपशब्दोपदेशः क्रियते। गावी अयम् अपशब्दः, एवं कर्तुं शक्यते वा? गोणी अयम् अपशब्दः, गोता अयम् अपशब्दः, गोपोतलिका अयम् अपशब्दः इति अपशब्दान् उपदिशति। साधु शब्दं न उपदिशति। अन्ते किम्? अत्र गौः इति शब्दः एव अवशिष्टः। अतः गौः इत्ययमेव साधु शब्दः इति जान। एवम् उभयरीतिः अपि भवितुमर्हति। प्रथमरीतिः का? गौः इति उपदिशतु, तेन अन्यत् सर्वं सः त्यजति। अथवा गावी, गोणी, गोता इति उपदिशतु, सः गौः इति शब्दं साधु शब्दं मत्वा स्वीकरोति। अथापि अपशब्दोपदेशः क्रियते गाव्यादिषु उपदिष्टेषु गम्यते एतद् गौरित्येषः शब्दः इति। अतः भवान् गाव्यादीनाम् उपदेशं करोतु, तेन गौः इत्येषः शब्दः इति। अतः उभयोपदेशपक्षः निराक्रियते। उपदेशपक्षः गुरुत्वात् त्यज्यते। इदानीम् उभयोर्मध्ये कतरः पक्षः ज्यायाम्? किं पुनरत्र ज्यायः? ज्यायः इति एकः शब्दः अस्ति, प्रशस्तवाचकः। प्रशस्त इति शब्दात् एषः शब्दः निष्पन्नः। नपुंसकलिङ्गः अस्ति ज्यायः, ज्यायसी, ज्यायासि। तदेव पुल्लिङ्गेऽपि अस्ति, ज्यायान्, श्रेयान्, स्वधर्मो विगुणः। तद्वदेव ज्यायान्। ज्यायसी चेत् कर्मणस्ते, ज्यायसी इति स्त्रीलिङ्गे अस्ति। तस्यैव नपुंसकलिङ्गपदं ज्यायः। अत्र विसर्गादिकं दृष्ट्वा अस्माभिः भ्रान्तैः न भवितव्यम्। एषः पुल्लिङ्गशब्दः, मनः शब्दः इव ज्यायः इति नपुंसकलिङ्गं पदं। किं पुनरत्र ज्यायः? अनयोः पक्षयोर्मध्ये भवान् पक्षद्वयम् इदानीम् उपस्थापितवान्। साधु शब्द उपदेशं स्वीकरोतु, अपशब्द उपदेशं स्वीकरोतु। किं पुनरत्र ज्यायः? वदति लघुत्वात् शब्दोपदेशः। लघीयान् शब्दोपदेशः, गरीयान् अपशब्दोपदेशः। वदति शब्दोपदेशः एव लघुः। गौः इत्युक्ते
पश्यतु अल्पः भवति उपदेशः गावी गोणी गोता गोपोतलिका इति अपशब्दानां पङ्क्तिः दीर्घा गुरुः गुरुर्भवति अपशब्दोपदेशः लघुर्भवति शब्दोपदेशः लघीयान् शब्दोपदेशः गरीयान् अपशब्दोपदेशः एकैकस्य शब्दस्य बहवो अपभ्रंशाः अपशब्दाः इति एतावत् कालम् उक्तवान् अपभ्रंशाः इति वदति इदानीं साधुशब्देभ्यः अपभ्रष्टाः कालान्तरे अपशब्दाः एते इति वयं स्वीकुर्मः साधुशब्देभ्यः एव अपभ्रष्टाः ते तर्हि गौः इति साधुशब्दः तस्य गावी गोणी गोता गोपोतलिका इत्येवमादयः अपभ्रंशाः अस्माकं मनसि भवति सर्वदा गौः एतदेव उदाहरणं शास्त्रे स्वीकरोति उदाहरणार्थमपि तदेव पदानां निमित्तमपि तदेव पुरतः कः जन्तुः दृश्यते गौः एव दृश्यते अतः तस्यैव उदाहरणं स्वीकृत्य प्रसिद्धम् उदाहरणमेव वदन्ति इत्यतः गौः इति दृश्यमानं वस्तु पुरतः द्वितीयं लघुत्वात् न केवलं लाघवं शब्दोपदेशेन इष्ट अन्वाख्यानं खल्वपि भवति एते गुरोः इष्टाः इति ज्ञानं शिष्यस्य भवति गावी गोणी गोता इत्यादयः गुरोः इष्टाः न इत्युपदेशेन गौः इत्ययं साधुशब्दः इति ज्ञानं शिष्यस्य भवेत् परन्तु उभयविधशब्दानां मध्ये इष्टाः शब्दाः के इति तस्य ज्ञानं न भवति यदि शब्दोपदेशं करोमि तर्हि सः लघुः अपि भवितुमर्हति किञ्च स एव मम इष्टः इत्यपि शिष्यः जानाति अतः अत्र फलद्वयम् एकं लाघवं द्वितीयम् इष्टान्वाख्यानम् कुत्र इष्टान्वाख्यानं खल्वपि भवति इति प्रयोजनद्वयम् तर्हि शब्दोपदेशमेव कुर्याम परन्तु शब्दोपदेशः केन प्रकारेण क्रियते इति अग्रिमचर्चा अथ एतस्मिन् शब्दोपदेशे सति किं शब्दानां प्रतिपत्तौ प्रतिपदपाठः कर्तव्यः अग्रिमः कश्चन सन्देहः अस्तु भवान् वदति शब्दोपदेशं करोतु इति वदति अपशब्दाः दीर्घ पंक्तौ सन्ति इति भवान् उक्तवान् साधुशब्दानां विषये का कथा कति साधुशब्दाः सन्ति ते न्यूनाः सन्ति वा कथमहं साधून् शब्दान् जानामि तत् पृच्छति शब्दोपदेशः नाम कः इति अहं न जानामि शब्दोपदेशः इत्युक्ते प्रतिपद उपदेशः किम् इति पृच्छति तत् किं प्रतिपद उपदेशः प्रतिपदपाठः पदं पदं प्रतिपदं प्रतिपदम् उपदेशः प्रतिपदं पाठः प्रतिपदपाठः एकैकं पदमादाय उपदिशति अथ एतस्मिन् शब्दोपदेशे सति भवान् शब्दोपदेशमेव सर्टिफै करोति भवान् तस्यैव पुरस्करणं करोति तर्हि किं शब्दानां प्रतिपत्तौ प्रतिपदपाठः कर्तव्यः गौः अश्वः पुरुषः हस्ती शकुनिः मृगः ब्राह्मणः एवं एकमेकं शब्दमादाय गौः गावौ गावः इति गुरुः एकवारं वदति छात्रः गौः गावौ गावः गां गावौ गाः एवम् अश्वः अश्वौ अश्वाः एतस्य नाम एव प्रतिपदपाठः तर्हि सः पृच्छति गौः अश्वः पुरुषः हस्ती शकुनिः मृगः ब्राह्मणः इत्येवमादयः शब्दाः पठिताः भवान् एतत् कुतः ज्ञातवान् भवान् कथम् एतत् पृच्छति इत्युक्ते सः वदति न अनभ्युपायः एषः शब्दानां प्रतिपत्तौ प्रतिपदपाठः अनभ्युपायः साधुशब्दानां ज्ञानाय प्रतिपदपाठः इत्ययं पक्षः
प्रतिपद पाठः न उपायः अनभ्युपायः न आदर्तव्यः तस्य स्वीकरणं न करणीयं। किमर्थम् एवं वदति? पश्यतु, मम हस्ते मोनियर् विलियम्स् डिक्शनरी अस्ति अथवा VS आप्ते डिक्शनरी अस्ति। यदि अहं शब्दकोशं स्वीकृत्य सम्पूर्ण शब्दान् पठामि तर्हि अहं लाभान्वितः खलु भवामि। किमर्थं नाभ्युपायः इति वदति इति चेत् वदति, पश्यतु, एवं हि श्रूयते बृहस्पतिरिन्द्राय दिव्यम्, एतत् वयं पूर्वमपि एकवारं पठनसमये दृष्टवन्तः। दिव्यं वर्षसहस्रं प्रतिपदोक्तानां शब्दानां शब्दपारायणं प्रोवाच नान्तञ्जगाम। किमासीत् इत्युक्ते बृहस्पतिः देवगुरुः सः इन्द्राय देवानां पत्ये इन्द्राय शब्दपारायणं कारितवान्। वयं पूर्वं दृष्टवन्तः इन्द्रव्याकरणम् इति सः रचितवान् इति। गुरुः वदति, शिष्यः अनुवदेत्। एवं सर्वेषां शब्दानां मुखतः कथनं, प्रपञ्चे यावन्तः साधुशब्दाः तेषां सर्वेषां शब्दानां पठनम् इति कुर्मः इति ते निश्चितवन्तः। शब्दपारायणं कृतवान्। साधुशब्दानां शब्दपारायणं, साधुशब्दानां पारायणं। कीदृशानां शब्दानाम् इत्युक्ते प्रतिपदोक्तानां शब्दानां। प्रतिपदोपदेश इत्युक्ते गौः इति शब्दमादाय अहं यथा पूर्वम् उक्तवान् सिद्धरूपाणां रटनं। गुरुः वदति, शिष्यः तथैव वदेत्। एवं रीत्या उक्तिप्रत्युक्तिरीत्या प्रतिपदपाठः द्वाभ्यां कृतः बृहस्पत्येन्द्राभ्यां। कियत् कालं कृतवन्तः इत्युक्ते दिव्यं वर्षसहस्रम्। अहं पूर्वमपि तस्य गणनाम् उक्तवान्। प्रायेण किमपि 13,20,00,000 दिव्यं वर्षसहस्रं। वर्षसहस्रम् 1,000 वर्षाणि देवानां गणनानुसारं नान्तञ्जगाम। बृहस्पतिश्च प्रवक्ता, इन्द्रश्च अध्येता। दिव्यं वर्षसहस्रम् अध्ययनकालः, न चान्तञ्जगाम। देवानाञ्च द्विजानाञ्च बुद्धिभूतं त्रिलोकस्य इत्यस्ति। बृहस्पतिः कः? देवानाञ्च द्विजानाञ्च बुद्धिभूतः अस्ति। बृहस्पतिः इत्युक्ते बुद्धिस्वरूपः, ज्ञानस्वरूपः बृहस्पतिः। तादृशः बुद्धिरूपः बृहस्पतिः अध्यापकः। देवानां पतिः इन्द्रः अध्येता। कीदृशः कुशलः स्यात्? देवानां पतिः सः। कालः कः? दिव्यं वर्षसहस्रम् अध्ययनकालः। नान्तञ्जगाम। शब्दपारायण पक्षे महान् क्लेशः अस्ति। यदि शब्दपारायण सरणिं स्वीकुर्मः तर्हि अस्मिन् जन्मनि वयं शब्दानां प्रतिपत्तिं प्राप्तुं न शक्नुमः इति उक्त्वा सः वदति, किं पुनरद्यत्वे? महाभाष्यकारः वदति, यः सर्वथा चिरञ्जीवति वर्षशतं जीवति। देवाः 1,000 कालं जीवन्ति। ते 1,000 दिव्यवर्षाणि अध्ययनं कृतवन्तः। भूलोकानुसारेण यः सर्वथा चिरञ्जीवति वर्षशतं जीवति। किमपि किमपि कृत्वा कायकल्पम् अथवा चवनप्राशं केमिकल् सर्वं स्वीकृत्यापि जीवति चेदपि, शरीरं सम्यक् परिपालयन् कश्चन जीवति चेदपि कियत् कालं जीवितुं शक्यते? वर्षशतं जीवितुं शक्नोति। 100 वर्षाणि। तत्रापि एकः श्लोकः अस्ति किल, तत्र अर्धभागं निद्रया गच्छति, अर्धभागं बाल्येन, अर्धभागं वार्धकेन, एवं कालः गच्छति। अध्ययनकालः इति पश्यामः चेत् अत्यन्तम् अल्पः अध्ययनकालः मनुष्यस्य स्वाभाविकः, तावदेव भवति। मनुष्यगणनया तु वर्षसहस्रम् इति एकं गणनया एव न शक्यते। अन्ततो गत्वा 100 वर्षाणि लभ्येरन्। यः सर्वथा चिरं जीवति, चिरञ्जीवी इत्युक्ते चेदपि 100 वर्षाणि एव। 100 वर्षाणि शब्दपारायणरीत्या शब्दान् पठामि इति अहं वक्तुं न शक्नोमि। पठनार्थम् अस्माकं जीवने विद्यमानः कालः पादभागः एव। सः वदति, जीवनं सम्पूर्णं पठनं पठनम् इति कृत्वा मा यापयतु।
भवता अन्य कार्याणि कानिचित् करणीयानि चतुर्भिः प्रकारैर्विद्या उपयुक्ता भवति केवलं पठनं कृत्वा मा समापयतु विद्यायाः उपयोगः कथं भवति आगमकालेन स्वाध्यायकालेन प्रवचनकालेन व्यवहारकालेन इतोपि सुन्दरतया वर्णनं कर्तुं न शक्यते कथं कालः यापनीयः इति वयमेकं श्लोकं वदामः किल व्यसनेन तु मूर्खाणां निद्रया कलहेन वा कालो गच्छति धीमताम् काव्यशास्त्र विनोदेन कालो गच्छति धीमताम् व्यसनेन तु मूर्खाणां निद्रया कलहेन काव्यशास्त्र विनोदः कथं करणीयः चतुर्भिः प्रकारैः आगमकालेन स्वाध्यायकालेन प्रवचनकालेन व्यवहारकालेन पठनार्थम् अस्माकं जीवने यः पादभागः अस्ति चतुर्भिः प्रकारैः विद्यार्जनं कुर्मः अर्जितायाः विद्यायाः फलं कीदृशं विद्यार्जनं कुर्मः विद्यायाः कुत्र कुत्र सम्बन्धः अस्ति इत्युक्ते चतस्रुषु अवस्थासु तस्याः विद्यायाः सम्बन्धः अस्ति आगमकालः स्वाध्यायकालः प्रवचनकालः व्यवहारकालः आगमकालः नाम अध्ययनकालः वेदाध्ययनकालः यत्किमपि पठामः आगमकालः स्वाध्यायः नाम गुरोः सकाशात् पठितस्य एकान्ते भूत्वा मननं विचारः रोमन्थनम् एतत् सर्वम् एवञ्च प्रवचनकाले अध्यापनं यदा करोति तदापि विद्या उपयुक्ता भवति तदपि करणीयम् इति अस्ति प्रवचनं करणीयम् स्वाध्याय प्रवचनाभ्यां न प्रमदितव्यम् इति तैत्तिरीयोपनिषत् बोधयति चतुर्थम् अस्ति व्यवहारकालः तस्य व्यवहारः कर्तव्यः व्यवहारकालेऽपि तस्य विद्यायाः उपयोगः भवति तदुपयुज्य वयं व्यवहरामः कथं व्यवहर्तव्यम् इति वयं जानीमः एषः विद्याम् अर्जितवान् इत्युक्ते व्यवहारेणापि ज्ञायते तर्हि साधुशब्दानाम् उपदेशः इत्ययं केन सम्बद्धः अध्ययनसम्बद्धः मुख्यतया अस्ति तर्हि अध्ययनार्थमेव दिव्यं वर्षसहस्रम् अपर्याप्तम् इति श्रुतिः अस्ति ऐहिकः सहस्रवर्षकालः न उपलभ्यते अस्माकम् ऐहिकः नाम अस्मिन् लोके शतं वर्षाण्येव उपलभ्यन्ते सम्पूर्णं वर्षशतम् अध्ययने व्ययीकरोमि इत्युक्ते अस्य विद्यायाः इतरासु तिसृषु अवस्थासु योजनं न भवति बहवः जनाः वदन्ति खलु अहं पठितुमेव संस्कृतभारतीम् आगतः मम अन्यत् किमपि न ददातु इत्युक्ते पतञ्जलिमुनिवरः दण्डेन ताडयति अस्मान् भवान् केवलं पठति चेत् न पर्याप्तं भवता मननं करणीयं पठितस्य पाठनं करणीयं संस्कृतेन व्यवहर्तव्यं व्यवहारः कर्तव्यः कथञ्चिदपि अर्थं स्वीकर्तुं शक्नोति सम्भाषणं करणीयम् अथवा अन्यथापि उपयोगः जीवने करणीयः अहं केवलं पठामि चेत् भवान् न प्राप्नोति भवान् पूर्णः न भवति भवान् अपर्याप्तः भवति तदेव सत्यमपि अस्ति अतः अर्जितायाः विद्यायाः अन्यत्र सर्वत्र उपयोगः कर्तव्यः स्वाध्यायः प्रवचनं व्यवहारः एवञ्च प्रतिपदोक्तानां शब्दानां साक्षात् पाठः अनभ्युपायः केन प्रकारेण विद्या उपयुक्ता भवति इति वदति तत्र च अस्य आगमकालेनैव आयुः पर्युपयुक्तं भवति आगमकाले एव भवतः आयुः समाप्तं भवति तस्मात् अनभ्युपायः शब्दानां प्रतिपत्तौ प्रतिपदपाठः एषः मार्गः नास्ति तर्हि किं करणीयं वदतु तर्हि कथम् इमे शब्दाः प्रतिपत्तव्याः पृच्छति किं कुर्मः शब्दानां ज्ञानार्थं किं करणीयम् किञ्चित् सामान्य विशेषवत् लक्षणं प्रवर्त्यम् इति वदति पश्यतु एवञ्च एवमस्ति स्थितिः इति वयं जानीमः एकं लक्षणं कर्तव्यं लक्ष्यः शब्दः येन लक्ष्यते तत् लक्षणम् इत्युच्यते अस्माकं लक्ष्यं किं शब्दः शब्द एव अस्माकं लक्ष्यः लक्ष्य लक्षणे व्याकरणम् इति वदति लक्ष्यस्य शब्दस्य
ज्ञानार्थं विद्यमानं प्रयत्नमेव व्याकरणशास्त्रं करोति लक्ष्यते अनेन इति लक्षणं सूत्रम् इति अर्थः सूत्रप्रणयनमेव पाणिनिः अस्त्रत्वेन स्वीकृतवान् लक्ष्यं शब्दं प्राप्तुं पाणिनेः उपकरणं सूत्रं सूत्रद्वारा शीघ्रातिशीघ्रं भवान् लक्ष्यं प्राप्तुं शक्नोति अमेरिका देशं प्रति पूर्वं स्वामी विवेकानन्दः महानौकया आगतवान् मासत्रयं चतुष्टयं अधुनातनकाले विमानेन गच्छामः एकदिनमपि न आवश्यकं कथञ्चिदपि शक्यते विमानेन गच्छतु नौकया गच्छतु शीघ्रातिशीघ्रं प्राप्तव्यं चेत् यः उपायः स्वीकर्तव्यः सः उपायः आदर्तव्यः साधुशब्दज्ञानम् अस्मिन् अल्पे वयसि ज्ञातव्यं चेत् कः उपायः इति किञ्चित् चिन्तनं करणीयं तद् वयं किञ्चित् चिन्तयामः इदानीं सामान्य विशेषवत् लक्षणं प्रवर्त्यं किञ्चित् लक्षणं कर्तव्यं सूत्रं कर्तव्यं कश्चन निर्देशः दातव्यः कः शब्दः कः ज्ञायते शब्दः ज्ञायते येन ज्ञायते तदेव लक्षणं यद् ज्ञायते तत् पदम् अथवा सः शब्दः इत्युच्यते एवञ्च तदेव शास्त्रम् अथवा सूत्रं लक्षणवाक्यं कीदृशं सामान्य विशेषवत् लक्षणं लक्षणं कीदृशं सामान्यवत् लक्षणं विशेषवत् लक्षणं किञ्चित् लक्षणं प्रथमं कथं भवेत् सामान्य विषयान् प्रतिपादयेत् तदनन्तरं पुनः अन्यदेकं लक्षणं करणीयं किम् इत्युक्ते विशेष विषयान् प्रतिपादयेत् बहु उत्तमतया चिन्तनं कृतवन्तः मनुष्यबुद्धेः विषये मनुष्यबुद्धेः प्रवर्तनरीतिविषये वैयाकरणाः मनुष्याणां बुद्धिः एवमेव अस्ति झटिति बहून् विशेषविषयान् वदामः चेत् कोऽपि ओह एतत् सर्वं न शक्यते इति त्यजन्ति अतः प्रथमं किं वदामः सामान्यतया इत्युक्ते सर्वत्र प्रसृततया विद्यमानं प्रथमं वक्तव्यं तदा छात्राः गृह्णन्ति स्वीकुर्वन्ति अनन्तरं पुनः वक्तव्यं पश्यतु भवता यः विषयः स्वीकृतः सः अस्मिन् विषये न प्रवर्तते एतद् विषये कश्चन विशेषविधिः अस्ति अन्यः अस्ति एतद् विषये निषेधः अस्ति एतद् विषये अपवादः अस्ति आरम्भ अतः किं करणीयं यथा मधुरं योजयित्वा औषधं दीयते बालाः न खादन्ति वृद्धाः न खादन्ति चेत् औषध सेवन समये किञ्चित् मधुरयोजनं क्रियते प्रथमस्वीकरणार्थं सामान्य लक्षणं किञ्चित् प्रवर्त्यम् आरम्भकाले एव विशेषवत् लक्षणं कुर्मः तर्हि झटिति तेषां रेसिस्टेन्स् भवति एतत् सर्वं न अवगन्तुं शक्यते एतत् सर्वं न ज्ञातुं न शक्नुमः इति तत्रैव स्थगयन्ति अतः अस्माकम् उद्देशः एतत् लक्षणं ग्रहीतव्यं शब्दोपदेशः ज्ञातव्यः इति अस्माकं लक्षणं चेत् किञ्चित् सामान्य विशेषवत् लक्षणं प्रवर्त्यम् सामान्यम् अस्य अस्ति इति सामान्यवत् वत् इति अत्र मतुप् प्रत्ययः मतुप् प्रत्ययं यदा कुर्मः अकारान्तत्वं चेत् तस्य वतुप् इति वा इति आदेशः भवति सामान्य वत् इकारः अस्ति चेत् मतिमान् नीतिमान् इति सर्वं भवति किन्तु अकारान्तत्वं चेत् वान् भवति धनवान् एवं सर्वं ज्ञानवान् विद्यावान् इति सर्वं भवति अतः किं करणीयं सामान्यवत् लक्षणं विशेषवत् लक्षणं प्रवर्तनीयं करणीयं येन अल्पेन यत्नेन महतो महतः शब्दौघान् प्रतिपद्येरन् अस्माकं लक्ष्यं किं येन अल्पेन प्रयत्नेन महतो महतः शब्दौघान् प्रतिपद्ये लक्ष्यम् अल्पः प्रयत्नः किन्तु बहूनां शब्दानां ज्ञानम् एतदेव किल आधुनिकजनानां सर्वेषामपि विचारः मम प्रयत्नः अल्पः भवतु मया प्राप्तव्यं बहु भवतु तं मनुष्यस्य स्वभावं ज्ञात्वा आचार्यः वदति सूत्रं किं करोति अल्पं प्रयत्नं करोतु पर्याप्तं किञ्चित् प्रयत्नं करोतु किन्तु भवान् किं प्राप्नोति महामहा शब्दज्ञानं प्राप्नोति इति
इच्छां वर्धयति। शास्त्राध्ययने रुचिं प्रदर्शयति। एवं रुचिः प्रदर्शनीया। तदा किं कुर्वन्ति? हो तर्हि अहमपि किञ्चित् पठामि इति अतीव पश्यतु, इतः एव कदाचित् मार्केटिंग जनाः प्रेरणां स्वीकृतवन्तः अपि स्युः। कथम् एतस्य उपस्थापनं करोति शास्त्रपठनस्य, तदपि व्याकरणम् इत्युक्ते बहूनां कष्टं यदा भवति तदा ईदृशप्रकारेण भवान् पठतु, आगच्छतु, सरलमेव, सूत्राणि सरलानि, आचार्यः पाणिनिः यद् रचितवान् अतीव उत्तमं लक्षणमस्ति इति सः एतादृशरीत्या अस्माभिः लक्षणं प्रवर्त्यं। तदा एव स्वल्पे आयुषि अल्पेन यत्नेन, कारणम् एतद्वयमपि अस्ति, आयुः अपि अल्पं, यत्नः अपि अल्पः एव भवेत्। पुनस्तत् इत्युक्ते अग्रे वदति, किं पुनस्तत्? वदतु तर्हि किं? सामान्यवत् विशेषवत् इति भवान् उक्तवान् किल, किं तत्? उत्सर्गापवादौ इति तत्र एकं शब्दं वदति। तर्हि किं तत् उत्सर्ग अपवादौ? तयोः स्वरूपं किं? सामान्यलक्षणम् उत्सर्गः इत्युच्यते, विशेषवत् लक्षणम् अपवादः इत्युच्यते। उत्सर्गापवादौ कश्चित् उत्सर्गः कर्तव्यः, कश्चित् अपवादः कर्तव्यः। उत्सर्गः इति सामान्यवत् एकः विधिः कर्तव्यः। किं भवति? एतेन बहूनां शब्दानां सिद्धिर्भवति। तर्हि पृच्छति, कथं जातीयकः पुनरुत्सर्गः कर्तव्यः, कथं जातीयकोपवादः कर्तव्यः, कथं जातीयकः? अत्र पृच्छति, जातीयर् इति एकः तद्धितप्रत्ययः अस्ति। जातीय इत्युक्ते कीदृशप्रकारकः इति अत्र अर्थः। जातीयर् प्रत्ययस्य, तत् जातिशब्दस्य सम्बन्धः नास्ति, प्रत्ययस्यैव नाम जातीयर् इति अस्ति। प्रकारवचने जातीयर् इति एकं सूत्रं। प्रकारं बोधयितुं जातीयर् प्रत्ययस्य उपयोगः कर्तव्यः। कथं जातीयकः उत्सर्गः? उत्सर्गलक्षणं किं जातीयकं, किं प्रकारकं, कथं भवति उत्सर्गः? अपवादलक्षणं किं जातीयकं, कथं भवति? वदति अग्रे, सामान्येन उत्सर्गः कर्तव्यः, विशेषेण अपवादः कर्तव्यः। पश्यतु, उदाहरणद्वयं दर्शयामि चेत् भवान् अवगन्तुं शक्नोति इति आचार्यः वदति। तद्यथा एकम् उदाहरणं दर्शयति। कर्मण्यण् इति एकं सूत्रं। तत् सूत्रं किं करोति? कर्मकारके उपपदे यदा कर्मकारकम् उपपदम् इत्युक्ते समीपपदम्, उप इत्युक्ते समीपं, समीपपदे भवति तदा अण् प्रत्ययं विधत्ते एतत् सूत्रम्। अण् इति कश्चन प्रत्ययः अस्ति, तस्य प्रत्ययस्य विधानं करोति। कदा इत्युक्ते धातोः अण् प्रत्ययः विधीयते। पाणिनि किं वदति? तत्र सूत्रे धातोः इति नास्ति, अस्माभिः तस्य अध्याहारः कर्तव्यः। धातोः इत्येव उक्तमस्ति तत्र, कस्मात् धातोः इति न उक्तं। जनरली धातोः सामान्यरीत्या कर्मण्यणि इति सूत्ररीत्या कर्मणि उपपदे सर्वेभ्यः धातुभ्यः इत्युक्ते धातु सामान्यात् इति स्वीकुर्मः। सर्वधातुभ्यः अण् प्रत्ययः भवति इति उक्तम्। तेन परन्तु सर्वेभ्यः धातुभ्यः अण् प्रत्ययः न भवति। यदि धातुः आकारान्तः भवति तर्हि अन्यः कश्चन प्रत्ययः भवति इति पुनः किञ्चित् विशेषं कृत्वा वदति, कप् प्रत्ययः। एतत् जानाति आचार्यः, तथापि सः किं करोति? प्रथमम् उपदेशकाले एवं न वदति आकारान्तं धातुं विना अन्य सर्वेभ्यः धातुभ्यः अण् प्रत्ययः विधीयते इति न उक्तवान्। प्रथमं किं विधत्ते? सर्वेभ्यः धातुभ्यः अण् प्रत्ययस्य विधानं कुर्मः कर्मणि उपपदे इति। तदा सः किं करोति? प्रवर्तते, प्रक्रियां दर्शयितुं प्रवर्तते। उदाहरणं, कुम्भं करोति इति कुम्भकारः इति एकः रूपमस्ति, वयं जानीमः। तत्र कुम्भशब्दे उपपदे, कुम्भपदं यदा उपपदे अस्ति, कृ धातुः अस्ति, तस्य अण् प्रत्ययः भवति। कृ धातोः आदिवृद्धिर्भवति। कुम्भ ऋकारस्य आदिवृद्धौ आर् इति रेफः उरण्ड्रपरः इति भवति। कुम्भकार कुम्भकारः
इति कल्पितवान्। तदा किं करोति, गोदः इति एकं रूपं, गां ददाति इति गोदः, गौ गौ गो इति कर्म, तद् कर्मपदम् उपपदं विद्यते, दा इति धातुः, तदानीमपि अण् प्रत्ययः भवति वा इति, अण् प्रत्ययः यदा आगच्छति तदा आचार्य तिष्ठतु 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 किञ्चित् तिष्ठतु, सत्यं मया एव उक्तं धातुभ्यः अण् विधीयते इति। भवान् अत्रापि अण् प्रत्ययं कर्तुं प्रवृत्तः, भवान् बहु बुद्धिमान्, बहु सम्यक् प्रोत्साहनं करोति, भवान् बहु सम्यक् कुर्वन् अस्ति, किन्तु तत्र कश्चन विशेषविधिः अस्ति, तं विधिम् अहं वदामि। कः विधिः आचार्य? स वदति, यदि धातुः आकारान्तः अस्ति तर्हि भवान् अण् प्रत्ययं मा करोतु, अन्यमेकं प्रत्ययम् अहं ददामि, तद् करोतु। कः प्रत्ययः? कप् प्रत्ययः। धातुः आकारान्तः अस्ति, अनुपसर्गः अस्ति, उपसर्गरहितः अपि अस्ति चेत् धातोः कप् प्रत्ययं करोतु, अण् प्रत्ययं मा करोतु। सर्वधातुभ्यः अण् प्रत्ययः अस्ति एव, चिन्ता मास्तु, किन्तु यदि धातुः विशेषः आकारान्तः धातुः चेत् भवान् किं करोतु, कप् प्रत्ययं करोतु इति। अतः किं करणीयं, भवान् कप् प्रत्ययं करोतु, गां ददाति इति गोदः इति मिलित्वा पश्यतु, एकं विषयम् एकत्रैव वक्तुं शक्नोति स्म, किन्तु एवं कथने विषयद्वयस्य ग्रहणं भवति। वयं वदामः किल, क्रमेण एव विषयः ज्ञातव्यः इति। अस्माकं सम्भाषणशिबिरेषु युगपत् कार्यद्वयं न वक्तव्यम् इति वयम् इतः एव प्रेरणां प्राप्तवान्। वस्तुतः अत्र सर्वत्र पाठनरीतिः पाठनपद्धतिरपि अस्ति। युगपत् कार्यद्वयं वदति चेत् सः ग्रहीतुं न शक्नोति। ज्ञातात् अज्ञातम् इति एक न्यायमाश्रित्य प्रथमं ज्ञातम् अण् प्रत्ययं कर्तुं प्रवृत्तं स्थगयित्वा इदानीम् अण् प्रत्ययं मा करोतु, कप् प्रत्ययं करोतु इति। सामान्यतया सर्वेभ्यः धातुभ्यः अण् प्रत्ययः भवेत् इति प्रथमं वदतु, तदनन्तरं तस्य यत्र यत्र अप्रसक्तिः अथवा अप्रवृत्तिः अथवा कोऽपि विशेषविधिः तर्हि तदनन्तरम् उच्यताम्। तद्यथा सामान्येन उत्सर्गः कर्तव्यः, तद्यथा कर्मण्यण्, तस्य विशेषेण अपवादः तद्यथा आतोनुपसर्गे कः, एवं रीत्या लक्षणं कर्तव्यम्। अतः प्रतिपदपाठः न कर्तव्यः, सः मार्गः नास्ति, अपि तु लक्षणमेव कर्तव्यम्। एतत् सर्वं लक्षणम्। इदानीं कर्मण्यण् इति एकं लक्षणं। लक्ष्ये कुम्भकारः इति शब्दः अस्ति। तं शब्दं कथमहं साधुशब्दं करोमि, तस्य समर्थनम् अहं करोमि। पाणिनिः एवमेव विधानं करोति, ओ एषः शब्दः ज्येष्ठैः प्रयुक्तः, तस्य शब्दस्य साधुत्वकल्पनं मम कार्यम्। अहम् अत्र अन्यत् किमपि न करोमि, मम कार्यं किं, सः सम्यक् जानाति, स्वस्य परिमितिं, स्वस्य कार्यव्याप्तिं जानाति, मया एतदेव कर्तव्यं, शब्दानां साधुत्वनिरूपणं मम कार्यम् इति ज्ञात्वा सः लक्षणविधानं करोति। शब्दानुशासनं नाम एतदनुशासनं किं रूपम् इत्युक्ते लक्षणरूपं। लक्षणरूपं एतत् शब्दानुशासनं करोति। अग्रे शब्दस्य अर्थः कः इति अग्रे विचार्यते। अथ जाति व्यक्ति पदार्थ निर्णयाधिकरणम्। इदानीं शब्दानां विषये निरूपितं, तर्हि इदानीं पदार्थ निर्णयः कर्तव्यः। पदानाम् अर्थः, शब्दानाम् अर्थस्य निरूपणं कीदृशमस्ति। जाति व्यक्ति इति विषयद्वयमस्ति। तत्र आदौ कश्चन विषयः अस्माभिः ज्ञातव्यः। आरम्भे एव वयम् एतत् दृष्टवन्तः। अथ गौरित्यत्र कः शब्दः इत्यत्र सासनालाङ्गूल ककुद खुरविषाणि यदस्ति तत् द्रव्यम्, आकृतिर्नाम जातिः इति विषयद्वयम् उक्तम्। गां दृष्ट्वा सः आकृतिम्, आकृतिः नाम अवयवसंस्थानमपि पश्यति, गोत्वविशिष्टजातिमपि जानाति। एवं चेत् शब्दस्य अर्थः कः, इदानीम् अत्र सा एव चर्चा, तस्य निर्णयः कर्तव्यः अस्माभिः। शब्दस्य अर्थः जातिर्वा, शब्दस्य अर्थः व्यक्तिर्वा, पदार्थः जातिः वा,
पदार्थः व्यक्ति वा? किमर्थं शास्त्रेषु एतद्विषये किञ्चित् चर्चा प्रचलति। मीमांसकाः किं वदन्ति? मीमांसकाः किं वदन्ति इत्युक्ते जातिम् अङ्गीकुर्वन्ति। किं तेषां मतम् इत्युक्ते व्यक्तीनाम् आनन्त्यात् व्यक्तीनां ग्रहणं न कर्तव्यं, तस्मात् तत् समवायात् द्रव्यस्य प्रतीतिः भवति, अतः जातिमेव वयं पदार्थं मन्यामहे इति मीमांसकाः वदन्ति। नैयायिकाः किं वदन्ति? व्यक्तिशक्तिवादिनां मते इत्युक्ते नैयायिकानां मते तेषां चिन्तनम् इत्युक्ते व्यक्तौ एव शक्तिः अस्ति। ते वदन्ति शब्दवाच्या व्यक्तिः, शब्देन वाच्या या अस्ति सा व्यक्तिः शक्यतावच्छेदकत्वेन जाति प्रतीति। जातिः कथं प्रतीयते? शक्यतायाः अवच्छेदकः अस्ति, बोधकः अस्ति जातिशब्दः। अतः व्यक्तिशक्तिः नैयायिकैः अङ्गीक्रियते, मीमांसकैः जातिः अङ्गीक्रियते। तर्हि वैयाकरणैः किम् अङ्गीक्रियते? वैयाकरणाः किं चिन्तयन्ति अस्मिन् विषये? कारणं शब्दशास्त्रविषये निर्णयकर्तारः वैयाकरणाः सन्ति। भवन्तः किं वदन्ति इति वदामि इति अग्रे भाष्यपङ्क्तिः गच्छति। इतः पूर्वं केन प्रकारेण व्याकरणशास्त्रं कर्तव्यम् इति विचारः कृतः। एतस्य पृष्ठभागे विद्यमान अवतारिका एषा प्रकारविशेषजिज्ञासा भाष्यम्। तत्र अन्ते किमुक्तं? सामान्येन उत्सर्गः कर्तव्यः, तस्य विशेषेण अपवादः इति वयम् उत्सर्ग अपवादस्य विषये दृष्टवन्तः। प्रथमं सर्वस्यापि सामान्यं लक्षणं कर्तव्यं, तदनन्तरं तस्य विशेषलक्षणं कर्तव्यम्, उत्सर्गः कथं कर्तव्यः, अनन्तरम् अपवादः कर्तव्यः। एवं कृत्वा धातु सामान्यं प्रथमं गृह्णातु, अनन्तरं विशेष धातुं गृह्णातु। एतादृश सामान्य विशेषवत् लक्षणं प्रवर्त्यम् इति स्पष्टम्। अपवादेन किं भवति? उत्सर्गस्य बाधा भवति, उत्सर्गः बाध्यते अपवादेन। इदानीं सामान्यतया अपि लोके वदामः, सर्वे बालकाः आगच्छन्तु इति। रमेश भवान् आगच्छतु इत्युक्ते विशेषतया तस्य नामोल्लेखं करोति चेत् सः पृथक् आगच्छति। एवं तदनन्तरं सिद्ध्यति। एतत् क्रमेण अस्माकं शब्दरूप सिद्धि। एवं रीत्या शास्त्रं कर्तव्यम् इत्युक्तम्। इदानीं तद् अधिकरणं समाप्तं, सः विचारः समाप्तः। इदानीं शब्दानुशासनम् इत्युक्ते आरम्भे अस्माभिः विचारः प्रदर्शितः। ध्वनिरूपः शब्दः, स्फोटरूपः शब्दः, एष एव वैयाकरणानां सिद्धान्तः। मीमांसकानां मते जातिः पदार्थः, नैयायिकानां मते व्यक्तिः पदार्थः, शाब्दिकानां मते ध्वनिरूपस्यापि शब्दस्य, व्यक्तिरूपस्यापि शब्दस्य, स्फोटरूपस्य शब्दस्य, जातिरूपस्यापि शब्दस्य ग्रहणम् इति अस्माकं श्रोत्रविषयीभूतः यः ध्वनिः अर्थबोधकः शब्दः एवं द्विविधमस्ति इत्युक्तं। तदनन्तरं किम् अङ्गीकृतम् इत्युक्ते अस्माभिः किं किं सिद्धान्तत्वेन अङ्गीकृतम् इति एकवारं वदामि। ध्वनिः अपि शब्दः इति। शब्देन किं भवति इति विचारे शब्देन अर्थविषयकं ज्ञानं भवति। तर्हि शब्दः अर्थबोधकः, ध्वनिः वा भवतु, स्फोटः वा भवतु, वाचकत्वेन शब्दत्वेन, तथापि उभयोरपि अर्थेन ध्वनिरूपशब्दादपि अर्थविषयकं ज्ञानं भवति। स्फोटरूपशब्दादपि अर्थविषयकं ज्ञानं भवति। उभयोरपि अर्थेन साकं सम्बन्धः अस्ति इति ज्ञायते। ध्वनिं वा स्वीकरोतु, स्फोटं वा स्वीकरोतु, लक्ष्यं किम्? अर्थबोधः भवेत्। तदेव वैयाकरणानां सिद्धान्तः। यत्किमपि करोतु, भवान् केनचित् प्रकारेण आगच्छतु, अस्माकं तत्सर्वं निर्बन्धः नास्ति। भवान् ध्वनिना एव गृह्णाति वा, स्फोटेन वा गृह्णाति वा, भवान् गृह्णातु अर्थं, तावदेव पर्याप्तं। तर्हि शब्दस्य यः अर्थः सः किं रूपः इति इदानीं विचारः। इदानीं घटः इति स्वीकुर्मः। घटः इति ध्वनिरूपः शब्दः।
इति स्वीकरोतु अथवा स्फोटरूपः वा भवतु तथापि घटः इत्युक्ते ज्ञानं भवति। कीदृश ज्ञानं भवति? कम्बुग्रीवादिमतः पदार्थस्य ज्ञानं भवति। तस्मिन् ज्ञाने घटव्यक्तिरपि विषयः भवति, घटशब्दस्य वाच्यः घटत्वम् इति यदस्ति तस्यापि तस्य किं नाम जातिः इति अस्ति, तस्यापि ग्रहणं भवति। वैयाकरणानां तर्हि जातिः पदार्थः वा व्यक्तिः पदार्थः वा इत्युक्ते वैयाकरणानां द्वैविध्यमस्ति। प्राचीनवैयाकरणाः नव्यवैयाकरणाः। प्राचीनवैयाकरणाः पदस्फोटम् अङ्गीकुर्वन्ति, वाक्यस्फोटमपि अङ्गीकुर्वन्ति। सः कश्चन महान् विषयः। वर्णातिरिक्तः कश्चन पदस्फोटः अस्ति इति एकः सिद्धान्तः। न पदानि सन्ति, तस्य पदस्फोटत्वं नाङ्गीकर्तुं शक्यते। पदानां संयोजनेन यद् वाक्यमस्ति वाक्यतः एव वाक्यस्फोटः इति मुख्यतया सिद्धान्तः। संस्कृतभारती वैयाकरण कीदृश इत्युक्ते वाक्यस्फोटस्य अंगीकर्तारः। अत एव वयं साक्षात् शिबिरे मम नाम श्रीरामः इति पाठयामः। अहं न पाठयामि तत्र गत्वा मम इति षष्ठी विभक्ति एकवचनं, नाम इति प्रथमा विभक्ति एकवचनं, श्रीरामः इति रामशब्दस्य प्रथमा विभक्ति, एवं सर्वं वयं ऑपरेशन कुर्वन्तः न भवामः। वयं तु वाक्यस्फोटे विश्वासं कुर्मः इत्यतः साक्षात् वाक्यानां निरूपणं वयम् अदेव एकरीत्या सत्यं। तेनैव अर्थबोधः जायते जनानाम् इति वैयाकरणानाम् एकः पक्षः। तं पक्षं नैयायिकाः नाङ्गीकुर्वन्ति, तत् त्यज्यताम्। किन्तु वाक्यस्फोट अङ्गीकर्तारः वैयाकरणाः, पदस्फोट अङ्गीकर्तारः। पदस्फोटमपि वयम् अङ्गीकुर्मः इत्यतः एव वयं पदस्तरे अपि अभ्यासं कारयामः। इदानीं बालकः बालकस्य, छात्रः छात्रस्य इति पदस्तरे अपि अभ्यासः क्रियते, किन्तु आदौ कुत्र आग्रहः क्रियते? वाक्यस्तरे एव आग्रहः क्रियते इत्यतः संस्कृतभारत्याः ये मूलकर्तारः वैयाकरणात् चेत् तेषां पश्यतु तस्य पृष्ठतः कियत् चिन्तनं कृतमस्ति इति। कुत्र बोधनं करणीयं, कस्मिन् स्तरे बोधनं, बहु सम्यक् चिन्तितवन्तः। ततः एवं वाक्यरचनाद्वारा बोधनम् इति वाक्यस्फोटस्य अङ्गीकर्तारः वैयाकरणाः इति एकः कश्चन विषयः। किन्तु अत्र कः विषयः इत्युक्ते ध्वनिरूपशब्दात् वा भवतु जातिरूपशब्दात् वा भवतु अर्थः ज्ञायताम्। किं पुनराकृतिः पदार्थः आहोस्वित् द्रव्यम् वदति। तदेव औदार्यं वैयाकरणं। यत् किमपि भवतु, यस्मात् कस्माच्चिदपि भवान् अर्थं जानातु, पदतः वा अर्थं जानातु, वाक्यतः वा अर्थं जानातु। अस्माकं लक्ष्यं सरलतया भवतः अर्थः ज्ञातव्यः, तावदेव अस्माकम् उद्देशः। घटव्यक्तिः विद्यते अस्ति, घटम् इति व्यक्तिः। सा एव व्यक्तिः घटस्य वाच्या। जात्याकृति व्यक्तयः पदार्थाः इति गौतमसूत्रम्। तत्र आकृतिः जाता भिन्ना एव। अत्र पदस्य अर्थः घटत्वं जातिः वा अथवा घटः इति द्रव्यं वा। जाति व्यक्ति पदार्थ निर्णयाधिकरणम् इति अस्य अधिकरणस्य नाम। उभयमित्याह अस्माकं मते पक्षद्वयमस्ति। केषाञ्चित् शास्त्रकाराणां पक्षे तावत् व्यक्तिः तत्र द्रव्यम् इत्युच्यते, व्यक्तिः एव पदार्थः। केषाञ्चित् तावत् जातिः एव आकृतिः पदार्थः। परन्तु व्याकरणशास्त्रे उभयमित्याह इत्युक्ते तत्र यदा तावत् एकमेव पक्षं स्वीकुर्मः अत्र शास्त्रे तदानीं केचन विषयाः तत्र असङ्गताः भवन्ति। व्याकरणशास्त्रे केचन विषयाः इदानीं केचन विचाराः प्रयोगाः असङ्गताः स्युः। अतः एकं स्वीकरोति इत्यपेक्षया उभयमपि अस्माभिः अङ्गीकर्तव्यं। किं कारणम् इत्युक्ते व्याकरणम् इति सर्वेषां सामान्यं शास्त्रम्। शास्त्रकाराः भिन्नाः भवन्तु, मीमांसकाः भवन्तु, नैयायिकाः भवन्तु, कैश्चित् यथा मया पूर्वम् उक्तं जातौ एव शक्तिः अङ्गीक्रियते, कैश्चित् तावत् व्यक्तौ एव शक्तिः अङ्गीक्रियते। परन्तु उभाभ्यामपि भिन्न भिन्न शास्त्रकाराभ्यां शब्दः एव प्रतिपाद्यते। उभाभ्यामपि
शास्त्रकाराभ्यां यः शब्दः प्रतिपाद्यते तस्य अन्वाख्यानं वैयाकरणैः कर्तव्यं तावदेव वैयाकरणानां कार्यं तर्हि आकृतिर्वा पदार्थः भवतु व्यक्तिर्वा पदार्थः अस्तु तदुभयमपि अङ्गीकृत्य अस्माभिः लक्षणं कर्तव्यम् उभयमित्याह कथं ज्ञायते जातिरपि पदार्थः व्यक्तिरपि पदार्थः इति कथं ज्ञायते किं प्रमाणं भवान् कथं वदति इति वदति भाष्यकारः उभयता हि आचार्येण सूत्राणि पठितानि आकृतिं पदार्थं मत्वा जात्याख्यायाम् एकस्मिन् बहुवचनम् अन्यतरस्याम् इत्युच्यते द्रव्यं पदार्थं मत्वा स्वरूपाणाम् एकशेष एकविभक्तौ इति सूत्रम् आरभ्यते पाणिनेः दृष्ट्या जातिरपि पदार्थः व्यक्तिरपि पदार्थः तदर्थं सः इदानीं पाणिनेः मतं किम् इति ज्ञातव्यं च अस्माभिः किं कर्तव्यं पाणिनेः सूत्रं स्वीकृत्य परिशीलनीयं महाभाष्यकारः परिशीलितवान् पाणिनेः मतं किम् इति ज्ञातव्यं चेत् सूत्राणि दृष्टवान् तत्र सः उभयविधसूत्राणि अपि दृष्टवान् पदस्य अर्थः जातिरपि इति पाणिनिः सूत्राणि रचितवान् पदस्य अर्थः व्यक्तिरपि इत्यपि तेन सूत्राणि विरचितानि सन्ति तत् किम् इति श्वः वयं विचारं कुर्मः किं वदति एतत् सूत्रद्वयं जात्याख्यायाम् एकस्मिन् बहुवचनम् अन्यतरस्याम् इति सूत्रं किं बोधयति जातिं बोधयति स्वरूपाणाम् एकशेष एकविभक्तौ इति सूत्रं किं बोधयति व्यक्तिं पदार्थं बोधयति अनयोः सूत्रयोः अर्थं तत्रत्य विचारं च वयं श्वः करिष्यामः अत्र वयं स्थगयामः ओम शांति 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 हरिः ओम तत्सत् श्रीरामकृष्णार्पणमस्तु अत्र एतेषु विषयेषु कश्चन सन्देहः अस्ति वा यत्किमपि अस्ति चेत् कारणम् अद्य सूत्रद्वयस्य विचारः कृतः इतः परं किञ्चित् विचाररीत्या गच्छति विषयः अवगतः वा ज्ञातं वा इदानीं भवता उक्तं किल इदानीं घटः इति वदति चेत् जातिः अथवा व्यक्तिः इदानीं घटम् इति वस्तु अपि वयम् अवगच्छामः घटजाति अपि अवगच्छामः आम् आम् किन्तु आनन्दः इति वदति चेत् आनन्दः इत्युक्ते तादृश तत्र पदम् अवगच्छामः वा जातिः अवगच्छामि वा तदपि पदमेव खलु उपनिषत् वदति किल आनन्द इति शब्दस्य अर्थं तैत्तिरीय उपनिषत् वदति आनन्दो ब्रह्मेति व्यजानात् वस्तुतया भवान् यद् वदति अहम् अवगच्छामि आनन्द शब्दस्य न न न अर्थमपि वदति आनन्द इत्युक्ते ब्रह्म अपि ब्रह्म इत्युक्ते किम् इत्युक्ते भवान् स्वीकरोतु ब्रह्म इत्युक्ते तस्य शब्दस्य अर्थम् उपनिषत् उक्तं भवान् पद्मकुमारजी एवं पृच्छति इति उपनिषत् जानाति अदेव पूर्वम् उक्तवती एव न जानामि सत्यमेव अहं वस्तुतः यदा भवतः एतत् कथनं शृण्वन् आसम् अहम् अवगतवान् इदानीं घटं पटः तादृशवस्तूनि यदा वदति वस्तु अपि अवगन्तुं शक्नोमि अथवा घटपटादि जाति अपि अवगन्तुं शक्नोमि द्वयमपि अङ्गीकरोमि किन्तु अन्य तादृशानि पदानि सन्ति किल तत्र कः बोधः भवति इत्येव जातिबोधः भवति वा अथवा वस्तुबोधः भवति वा तत्र आनन्दः इत्युक्ते किमपि वस्तु अस्ति वा अहं पृच्छामि आनन्दः इति वस्तु अस्ति चेत् वस्तुबोधः भवति आनन्दः इति वस्तु नास्ति चेत् तदर्थबोध प्रतीतिः भवति इदानीं घट इति वयं वदामः चेत् प्रथमं मनसि तस्य किम् आगच्छति इत्येव चर्चा प्रथमं मनसि किम् आगच्छति तद् बोधयितुं कः शब्दः अस्माकं तदेव स्फोटः इति वदति स्फोटद्वारा मम मनसि यद् आगतं तस्य प्रकटनाय विद्यमानपदमेव ध्वनिः इति वदति तदेव इदानीं त्रयम् उक्तं किल ध्वनिः इति उक्तं स्फोटः इति उक्तं शब्दः इति उक्तं ध्वनिरेव शब्दः अस्तु अस्तु सत्यं शब्दः इत्येतत् ध्वनिमध्ये अपि भवति शब्दः इत्येतत् स्फोटे अपि भवति इति वदति सत्यं शब्दं कामन् वर्ड् अस्ति स्फोटम् अपि वदति शब्दः ध्वनिमपि वदति भवान् किं स्वीकरोति इत्युक्ते वैयाकरण उभयमपि स्वीकुर्वन्ति तयोः उभयमपि लक्ष्यम् आनन्द इत्यनेन शब्देन किं वाच्यं भवति भवतः मनसि किम् आगच्छति रूपं नास्ति किल आनन्दः इत्युक्ते तत्र
जाति एव आनन्तजाति स्वीकरोति वा तदा दुःखम् इति अन्येक जाति आनन्दः इति अन्येक जाति एवं वा जातिविशेषः भाव प्रयोगाः किल क्रोधः क्रोधः तादृशः किमपि भवतु भावाः इति सत्यं भावाः वस्तु चेत् सरलमस्ति अवगमने इदानीं सम्यक् अस्ति तद् निर्देशः अपि बहु समीचीनः इत्युक्ते घटः इत्युक्ते घटवस्तु अपि अवगच्छामि अथवा घटजाति अपि अवगच्छामि तेन इति चिन्तितं न जानामि तद् किं तत् भवति एतत् शास्त्रकाराणां विचारः द्रष्टव्यः ते ततः किम् अर्थं स्फुटन्ति इति एकवारं द्रष्टव्यं कथम् अर्थं क्षम्यताम् आचार्याः तत्र गुणविषयेषु तत्र गुणत्वं जातिर्नास्ति इति कश्चन भागः श्रुतः इति भाति तत्र रूपरसगन्धस्पर्शादिवत् एव किल इदानीम् आनन्दः इति आमाम् तत्र रूपत्वं जातिर्नास्ति इति नैयायिकमतं किञ्चित् श्रुतं वर्तते अतः तादृशविषयेषु अत्र इदानीं भवदुक्तप्रकारेण तत्र वस्तूनि घटवद् यानि वस्तूनि सन्ति तादृशेषु एव तत्र त्वं त्वम् इति यद् उपयुज्यते अस्माभिः तस्य जातित्वेन तस्य एव स्वीकारः न तु गुणत्वं जातिः इति उक्तिः आमामाम् सत्यं गुणत्वं जातिः नास्ति इति अङ्गीकृतं किन्तु वस्तु अस्ति वा गुणः इदानीं गुणः इति एकः पदार्थः नैयायिकानां मते द्रव्यगुणकर्म सामान्य विशेष समवाय अभावः सप्तपदार्थाः सप्तपदार्थेषु ते गुणं स्वीकुर्वन्ति गुणशब्दस्य पदार्थस्य वस्तुत्वं सर्वदा नास्ति इति भाति इदानीं अहं बहु नैयायिकानां मतं न जानामि इदानीं तद् किञ्चित् वैयाकरणसिद्धान्तम् अनुसरामः कारणं किञ्चित् तत्र टच् आवश्यकं तादृशशास्त्राध्ययनं वैयाकरणदृष्टिः तर्कविषयः नास्ति तर्कविषयः न तर्कविषयं केवलम् उक्तवान् तेषां चिन्तनं किम् इति मीमांसकानां नैयायिकानां मतं किन्तु शब्दविषये निर्णयकर्तारः अन्ततो गत्वा वैयाकरणाः ते उभयमपि अङ्गीकुर्वन्ति अहमपि विद्यार्थी भवामि व्याकरणविद्यार्थी किन्तु एवं श्रुतमिति कारणेन पृष्ठत्वात् उक्तमेव अस्तु अस्तु सम्यक् अत्र एवमपि अस्ति किल अनन्तरम् इदानीम् अर्थत्रयम् उक्तं किल एकं तु किं वदामि स्फोटः अन्यं तु ध्वनिः अन्यं तु शब्दः किल सत्यम् इदानीं स्फोटः इति कारणेन तस्य आन्तरिकार्थः ध्वनिः अवगन्तव्यः वा तद् वयम् एकदिने इदानीं समाप्तिपूर्वम् अर्धघण्टा तदेक लघु चर्चां चिन्तितवान् किं वदति स्फोटशब्देन किम् उच्यते अष्टविधस्फोटाः सन्ति इति वदन्ति व्यक्तिस्फोटः जातिस्फोटः पदस्फोटः एवम् अष्टविधाः सन्ति लघुविचारं वयं कुर्मः वा आमामां सम्यक् निश्चयेन स्फोटविषये कारणं किन्तु विषयः कवर् न भवति सः विषयान्तरं भवति तद् किन्तु अस्तु तत् विषये तद् सैड् भवति तद् किन्तु अन्य विषयं चर्चयितुं शक्नुमः नो चेत् इदानीं पश्यतु पस्मशान्निकं यत् समापयतु अनन्तरं वयं तु अनन्तरं तद् विचारयामः तस्य विचारं पृथक् कुर्मः येषाम् इच्छा अस्ति तादृशाः आगच्छेयुः वयं तादृश चिन्तनं न बहवः इच्छामः अहमपि इच्छामि तदेव वयम् इच्छामः ते सर्वे आगच्छन्ति किल तस्मात् तादृशविचारान् कुर्मः तत्रैव एतस्य प्रयोगः खलु उत्तमम् इदानीं बहु भवान् यत् वदति तत्र किं वदामि अर्थचिन्तने वा अथवा पदग्रहणे वा सूक्ष्मता तु आगच्छति तत्तु निश्चितमेव शास्त्राध्ययनेन तद् सम्यक् अस्ति नमस्ते जी आनन्दः इति शब्दः अनिर्वचनीय लिस्ट् मध्ये आगच्छति इति पूर्वं मया पठितम् आमामां भगिनि अहं केवलं आनन्दः इति केवलम् उदाहरणार्थं पृष्टवान् भगिनि मम महोदय मम चिन्तनम् एवमस्ति यदि आनन्दमेव ब्रह्म इति भवति चेत् ब्रह्म एकमेव अस्ति अतः जातिः न भवति इति आमां तद् आनन्दः इति त्यजतु इदानीं मम प्रश्नः कः अस्ति तत्र इत्युक्ते इदानीं यदा घटः इति वदति अथवा पटः इति वदति अथवा दण्डः इति वदति तत्र जातित्वमपि वयम् अवगच्छामः
अनन्तरं तस्य किं वदामि तद् पदार्थमपि अवगच्छामः। आम्। तादृशं सर्वेषु पदेषु भवति वा इति प्रश्नः। तावदेव चर्चां कुर्मः महोदय। सम्यक् सर्वे चिन्तयन्ति किल। बहु भवती आनन्दम्। इदानीं यदुक्तवती एकम् इत्युक्ते तद् एकं जातिः वा एक व्यक्तिः एव वा तदपि एका चर्चा। एकं चेत् तद् जातिरेव वा स्वरूपस्य जातिरपि एकं तत्र जाति नास्ति व्यक्ति इति किमपि नास्ति तद् अस्ति तावदेव तदेव अस्ति। स्वरूपस्य वस्तु जाति नास्ति किल कथं कथं तद् वदति? रूपं जाति वा व्यक्ति वा इत्येव प्रश्नः। ब्रह्म इति जातिः वा व्यक्तिः वा इति पृच्छति। एकमेव चेत् इदानीं भवती उक्तवती तद् व्यक्तिरेव इति। तद् एकमेव चेत् किमर्थं जातिः न? अन्य वस्तु चेत् जातिः अस्ति। शास्त्रप्रमाणमस्ति वा इत्येव अस्माकं अन्य व्यक्तिषु अपि अस्ति चेत् तद् जातिः। द्रव्य जाति गुण कर्म अन्य वस्तु चेत् सप्त वक्तव्यं किल। आनन्दम् इत्युक्ते स्वरूपम् इति मन्यामि अहं मन्यते। सम्यक्। भवतु महोदय सम्यक् विचारं करोतु विचारं कुर्मः तदेव अस्माकं लक्ष्यं। व्याकरणशास्त्र अध्ययने लक्ष्यं विचारः कर्तव्यः तदेव उद्देशः। अस्तु सम्यक्। इदानीं महोदय धन्यवादः। बहु सम्यक्।